प्रियाः श्रोतारः, आगतोऽस्मि पुनीतत्रिपाठी संस्कृत साप्ताहिकीति कार्यक्रमम् अवलम्ब्य। कार्यक्रमेऽस्मिन् भवन्तः सर्वे शृण्वन्ति अनेकान् विषयान्। तावत् आगच्छन्तु, कार्यक्रमस्यास्य शुभारम्भः मङ्गलाचरणेन सह क्रियते अस्माभिः। सर्वप्रथमं सुभाषितेन सह उपस्थितास्ति सहयोगिनी ऋचा झा। शृण्मस्तावत्। चिता चिंता समाप्रोक्ता बिंदुमात्रं विशेषता, सजीवं दहते चिंता निर्जीवं दहते चिता। अर्थात चिंता और चिता दोनों समान है, इनमें बिंदु मात्र का ही अंतर है। चिता मरे हुए को जलाती है, जबकि चिंता जीवित व्यक्ति को अंदर ही अंदर जला देती है, उसकी मानसिक शांति छीन लेती है। इसीलिए हमें चिंता से बचना चाहिए और अपने मन को शांत और प्रसन्न रखना चाहिए। भवन्तः यथा जानन्ति, संगीतं विना मनुष्यस्य सकारात्मक जीवनस्य सुखस्य च अनुभवो नैव भवति। तर्हि मधुर संगीतैः सह प्रसंगानुभागं श्रावयति मम सहयोगिनी रिंकू जोशी। वन्दे नवगणश्यामं पीतकौशेयवाससं, सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतिः परं, राधेशं राधिका प्राण वल्लभं वल्लवीसुतं, राधा सेवितपादाब्जं राधावक्षः स्थलस्थितं, राधानुगं राधिकेष्टं राधापहृतमानसं, राधाधारं भवाधारं सर्वाधारं नमामि तं, राधाहृतपद्ममध्ये च वसन्तं सन्ततं शुभं, राधा सहचरं शश्वद् राधाज्ञा परिपालकं, ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराश्रयं, तं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। श्रोत्री समूहाः, साम्प्रतं कालः समागतः संस्कृत साप्ताहिकी वार्तायाः। सप्ताहपूर्वं घटितानां घटनानां वार्तां संकलय्य प्रस्तुतः अस्ति मम सहयोगी पुरुषोत्तम शर्मा, यः द्रुतगत्या वार्ताः प्रस्तौति। शृणोतु कृपया तावत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना बुधवासरे मध्यप्रदेशस्य धार जनपदात् स्वस्थ नारी सशक्त परिवारः इति अभियानेन सह अष्टमस्य राष्ट्रिय पोषण मासस्य शुभारम्भो विहितः। तेन राज्ये आदिसेवा पर्वणः अपि उद्घाटनं कृतम्। केन्द्रीय गृहमन्त्री अमित शाह नवदिल्ल्याः त्यागराज क्रीडाङ्गणे सेवा पखवाड़ा इत्यस्य उपक्रमस्य भागरूपेण 15 प्रमुख कल्याणकारी योजनानां समुद्घाटनं कृतवान्। सोमवासरे सितम्बर मासस्य 15 दिने आचार्यो देवव्रतः महाराष्ट्रस्य राज्यपालत्वेन शपथग्रहणं कृतवान्। असौ संस्कृतभाषायां शपथं स्वीकृतवान्। सर्वोच्च न्यायालयेन वक्फ विधेः स्थगनं निराकृतम्। परं 25-2000 वक्फ संशोधन अधिनियमस्य कतिपयेषु प्रावधानेषु स्थगनं कृतम्। अल्पसंख्यक कार्यमन्त्री किरेन रिजिजू वक्फ संशोधन विधेयकस्य विषये सर्वोच्च न्यायालयस्य निर्णयस्य स्वागतम् अकरोत्। भारतस्य कुन्तक प्रक्षेपकः नीरज चोपड़ा 84.85 मीटरमितं कुन्तक प्रक्षेपण पुरस्सरं 25-2000 विश्व एथलेटिक्स प्रतिस्पर्धायां पुरुषवर्गस्य निर्णायकद्वन्द्वे प्रविष्टवान्। प्रियाः श्रोतारः, भवतां समेषां जिज्ञासानां समाधानाय, ज्ञानाभिवर्धनाय च ज्ञान विज्ञान क्रमस्य प्रभागे सुरेश चन्द्र शर्मणा सह उपस्थिताः वर्तन्ते महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिष विभागे सहायकाचार्याः डॉक्टर नवीन शर्मा महाभागाः। ज्ञानसंवलितम् एनं प्रभागम् आगच्छन्तु, मिलित्वा शृण्मः। अयि संस्कृत सुरभारती समुपासकाः प्रियाः श्रोतृवर्याः, प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां हार्दिकम् अभिनन्दनं स्वागतं च। मित्राणि,
आकाशवाण्याम् अस्माभिः सह संवादाय अद्य विराजन्ते हरियाणा प्रदेशस्थस्य महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य ज्योतिषाचार्याः डॉक्टर नवीन शर्मा वर्याः। नवीन शर्मा महाभागानाम् आकाशवाणी पक्षतः हर्षातिरेक अभिनन्दन वचोभिः हार्दिकम् अभिनन्दनं स्वागतं च करोमि। अहं सुरेश चन्द्र शर्मा। सर्वेभ्यः नमो नमः। आकाशवाण्याः सर्वेषां कार्यकर्तॄणां हार्दिकम् अभिनन्दनम्। येषां सहयोगेन संस्कृतसमाचाराः आकाशवाणी माध्यमेन प्रसार्यन्ते। कार्यक्रमेऽस्मिन् समुपस्थितानां डॉक्टर सुरेश शर्मणामपि अभिनन्दनं करोमि। शर्मा महोदयाः संवाद प्रभागस्य प्रथमे अंशे प्रश्नः यत् कर्म विना जीवनस्य किमपि लक्ष्यं न सिद्ध्यति। वयं पश्यामः यत् कर्म जीवनस्य मूलम्, अतः किन्नाम कर्म इति ज्ञातुं जिज्ञासा। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति द्विविधं भेदत्वेन जायते। प्राक्तन कर्मणोऽपि वयं विभागद्वयं कर्तुं शक्नुमः। संचित कर्म, प्रारब्ध कर्म चेति। एवं प्रकारेण ज्योतिषमर्मज्ञैः जन्मजन्मान्तरेषु अर्जितानां कर्मणां मुख्यरूपेण त्रयो भेदाः स्वीकृताः। क्रियमाण कर्म, संचित कर्म, प्रारब्ध कर्म च। प्रप्रथमं क्रियमाण कर्म। वर्तमानजीवने मानवः स्वेच्छानां पूर्त्यर्थं निरन्तररूपेण प्रयत्नशीलो भवति। वर्तमानजीवने वयं यानि कर्माणि कुर्मः तानि सर्वाणि क्रियमाण कर्माणि कथ्यन्ते। पुनश्च संचित कर्म। क्रियमाण कर्मभिः यः अनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। अनेन प्रकारेण अनेकेषु जन्मसु कृताः शुभाशुभकर्मणां संस्कारः मनसि संगृहीताः जायन्ते, येन मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रहः संचितकर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचितकर्मेभ्यः अल्पांशभोगस्य कारणेन प्राप्यते। पुनश्च तृतीये प्रारब्धकर्म। पूर्वजन्मनि अस्माभिः कृतसञ्चितकर्मणां यः कर्मफलांशः न भोक्तः तस्य भोगार्थं जीवेन प्राणिना वा नवीनशरीरधारणं क्रियते। यतो हि नवशरीरधारणं विना एतेषां भोगं न कर्तुं शक्यते। अयमेव फलांशः प्रारब्धकर्मेति उच्यते। अनेन प्रकारेण क्रियमाण कर्मभिरेव संचितकर्म प्रारब्धकर्म च निर्मीयेते। अतः मानवेन उभयकर्मणोः चिन्तां न कृत्वा क्रियमाणकर्मणः विषये एव चिन्तनीयम्। क्रियमाणकर्मेव सुष्ठुरूपेण करणीयम्, यस्मात् वर्तमानं भविष्यं च सकारात्मकम् उन्नतिदायकं च भविष्यतीति। पूर्वजन्मसु कृतपापकर्मणां परिणामस्वरूपं यानि सुखदुःखादीनि प्रारब्धरूपेण वर्तमानजीवने प्राप्यन्ते तेषां व्यर्थस्य चिन्तनेन नास्ति कोऽपि लाभः। अतः संचितकर्मणः प्रारब्धरूपेण फलभोगेव सहर्षरूपेण स्वीकरणीयः। एवञ्च क्रियमाणकर्मणां सुष्ठुरीत्या उत्तमकर्मभिः परिष्कारैव मानवाय हितकरं भवति। मानवः क्रियमाणकर्मसु एव स्वतन्त्रो अस्ति, यस्य सः लाभ प्राप्तुं शक्नोति। संचित प्रारब्धकर्मणोः प्राणिनः मानवस्य वा अधिकारो न भवति। अतः उभयोः विषये चिन्ता न करणीया, अपि तु क्रियमाणस्य विषये एव सकारात्मकरूपेण चिन्तनीयम्। बहुशोभनम्। आचार्यवर्याः कर्म कतिविधम् इत्यस्मिन् विषये अपि शास्त्रवचनम् उपस्थापयन्तु। कर्म सिद्धान्तानुसारं कर्म विना किमपि फलं नैव प्राप्यते। मानवेन
कृतशुभाशुभकर्मणां फलानि इह जन्मनि पुनर्जन्मनि वा अवश्यमेव भोग्यानि भवन्ति। गीतानुसारं शुभाशुभकर्मणः चयनस्य अधिकारः मानवस्य एव वर्तते। अतः कर्मानुसारमेव शुभाशुभानि फलानि अपि प्राप्यन्ते। ज्योतिर्विज्ञाने कर्मणो गतिः प्राक्तन कर्म क्रियमाण कर्मेति भेदत्वेन संजायते। अत्र प्राक्तन कर्मणो अपि भागद्वयं भवति, संचितकर्म प्रारब्धकर्म चेति। क्रियमाण कर्मभिरेव संचितकर्म प्रारब्धकर्म च निर्मीयते। अतः मानवेन क्रियमाण कर्मणां विषये एव चिन्तनीयम्। यतो हि क्रियमाण कर्मभिः योऽनुभवः प्राप्यते सोऽनुभवः संस्काररूपेण मनसि विद्यमानो भवति, यः मृत्योरनन्तरं जीवेन सार्धं गच्छति। एवं प्रकारेण अनेकेषु जन्मसु कृतानां शुभाशुभकर्मणां संस्काराः मनसि संगृहीताः जायन्ते। यैः मनसः एव एको भागः निर्मीयते। संस्काराणाम् अयं संग्रह संचितकर्मेति कथ्यते। पुनर्जन्मनि नवजीवनम् एतेभ्यः संचितकर्मेभ्यः अल्पांशभोगस्य कारणेन एव प्राप्यते। शर्म महोदयाः कृपया कर्म सिद्धान्तस्य इतोपि गहन दृष्टिं स्पष्टीकुर्वन्तु। सुकर्मणा व्यक्तेः पूर्णं सन्तुलितः च विकासो भवति। गृहे परिवारे च सुखमय वातावरणस्य निर्माणं जायते, येन अस्माकं परिवारः देशः सुदृढः समृद्धश्च भवति। राष्ट्रस्य प्रगत्यर्थम् आर्थिक सम्पन्नतां प्राप्त्यर्थं च आवश्यकं भवति यत् सुकर्मणः नूतनावसराः उत्पादनीयाः, येन अस्माकम् अर्थव्यवस्थायाः समाजस्य च विकासो भवेत्। मानवजीवनस्य प्रत्येकस्मिन् क्षेत्रे कर्मणः महद योगदानं वर्तते। कर्म विना धर्मार्थ काम मोक्ष पुरुषार्थ चतुष्टयमपि न सम्भवति। आचार्य महोदयाः कर्मणः वैशिष्ट्यं प्रतिपादयन् कर्म विषये इतोपि स्पष्टीक्रियताम् यत् मानवेन कथं कर्म करणीयम्। अस्माभिः सर्वदैव ध्यातव्यं यत् भाग्यस्य अपेक्षया कर्मणः महत्त्वम् अधिकं वर्तते। कर्म तु मानवस्य हस्ते अस्ति, परन्तु भाग्यं कदा प्रस्फुटितं भविष्यति इति न जाने। अतः कदापि भाग्यस्य प्रतीक्षा न करणीया। सर्वदैव पूर्ण मनोयोगेन कर्म करणीयम्। जीवनस्य उन्नतिः भाग्यस्य प्रतीक्षया न, अपि तु कर्मणैव सम्भवति। वारं वारं कर्मणा साफल्यम् अवश्यमेव प्राप्यते। अतीव शीघ्रतायां कदापि किमपि कर्म न करणीयम्। यतो हि शास्त्रेषु उक्तमस्ति यत् सहसा विदधीत् न क्रियां विवेकः परमापदां पदम्। शास्त्रवचनं वर्तते यत् यः जनः मित्रैः आप्तपुरुषैः वा परामर्शं स्वीकृत्य स्वबुद्धया विचारं कृत्वा कर्म करोति स लक्ष्म्याः यशसः वा पात्रं भवति। कर्मणा तु स्वयमेव विधाता अपि आबद्धो भवति। मान्यवर्याः कर्म विषये भवद्भिः ख्यापितैः शास्त्रीयवचनैः वयम् आनन्दिताः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। पुनरेकवारम् आकाशवाण्याः सर्वेषां कार्यकर्तॄणां प्रबन्धसमिते सदस्यानां विशेषतः डॉक्टर सुरेश शर्मणां हार्दिकं धन्यवादं करोमि यत् अस्मिन् परिचय कार्यक्रमे माम् आहूतवान्। नमो नमः। संस्कृत समुपासकाः अयि श्रोतारः, संस्कृत संसारे उत्पद्यमानानां संगोष्ठीनां कार्यशालानां च विषयान् आधृत्य उपस्थितास्ति अस्माकं सहयोगिनी सुषमा कुमारी। सा सविस्तारं प्रतिपादयति अमुम् अनुभागम्।
कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये स्नातकोत्तर एकांश इत्यस्य राष्ट्रिय सेवा योजनायाः तत्त्वावधाने अक्टोबर 2 तारिकां यावत् प्रवर्तिता स्वच्छता ही सेवा इति अभियानं शुभारम्भितम्। अवसरे अस्मिन् तत्रत्य दर्शन विभागाध्यक्षया पर्यावरण मंचस्य संयोजकेन डॉक्टर धीरज कुमार पाण्डेयेन च प्रोक्तं यत् स्वच्छता पर्यावरण संरक्षणं च परस्परं सम्पृक्तौ स्तः। तत्र एतेन विश्वविद्यालयेन पर्यावरण वन विभागेन च संयुक्त तत्त्वावधाने वृक्षारोपण कार्यक्रमः अपि समायोजितः। एषः कार्यक्रमः प्रधानमन्त्रिणः श्री नरेन्द्र मोदिनः जन्मोत्सवे आयोजितः। विश्वविद्यालये अस्मिन् राष्ट्रिय सेवा योजना एवं वेगन आउटरिंग इत्यस्य संयुक्त तत्त्वावधाने फूड प्लैनेट एंड हेल्थ इति विषयम् आलक्ष्य वेबिनार सम्मेलनम् अपि समायोजितम्। ICPR कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने नवाह्निक व्याकरण महाभाष्य कोश इति विषयम् आलक्ष्य आयोजिता एका एकदिवसीया राष्ट्रिय संगोष्ठी। श्रोतारः एतस्मिन् कार्यक्रमे बालेभ्यः अपि अनुभागः समाहितो वर्तते। बालानां सुखबोधाय ज्ञानानुरञ्जनाय बालवल्लरी प्रभागः कथ्यते अस्माकं सहयोगी गणेश हेगड़े वर्येण। शीर्षकम् अस्ति चतुरः काकः। पुरा एकः काकः आसीत्। सः बहु पिपासितः आसीत्। सः जलार्थम् इतस्ततः भ्रमत्। तदा ग्रीष्मकालः आसीत् इत्यतः कुत्रापि जलं न लब्धम्। काकः कष्टेन बहु दूरम् अगच्छत्। तत्र सः एकं घटम् अपश्यत्। काकस्य अतीव सन्तोषः अभवत्, किन्तु घटे स्वल्पमेव जलमासीत्। जलं कथं पिबामि इति काकः अचिन्तयत्। सः एकम् उपायम् अकरोत्। शिलाखण्डान् आनीय घटे अपूरयत्। जलं घटस्य उपरि उपरि आगच्छत्। अनेन काकः जलं पीत्वा सन्तोषेण अगच्छत्। मे प्रियाः बान्धवाः, सकल कार्यक्रमस्य अवसानम् एतेन प्रभागेन एक भारत श्रेष्ठ भारत इत्यनेन सह भूयते। प्रभागोऽयं प्रस्तूयते मम सहयोगी ललितमोहन तिवारी इत्यनेन। प्रथमं वाक्यमस्ति सम्पूर्णे भारतवर्षे नवरात्रि पर्व श्रद्धया उल्लासेन च समाचर्यते। संपूर्ण भारतवर्ष में नवरात्रि पर्व श्रद्धा और उल्लास के साथ मनाया जाता है। उड़िया भाषा में समग्र भारतवर्ष रे नवरात्रि पर्व श्रद्धा और उल्लास सहित पालन करा जाए। द्वितीयं वाक्यम् अस्ति अयं पर्व 9 दिनानि यावत् आमान्यते। यह पर्व 9 दिनों तक मनाया जाता है। उड़िया भाषा में एहि पर्व 9 दिन पर्यंत पालित हुए। तृतीयं वाक्यम् अस्ति अस्मिन् पर्वणि देव्याः 9 स्वरूपाणां पूजा भवति। इस पर्व में देवी के 9 स्वरूपों की पूजा की जाती है। उड़िया भाषा में एहि पर्वरे देवी का 9 स्वरूपंकर पूजा करा जाए। चतुर्थं वाक्यमस्ति एतेषु दिवसेषु भक्ताः उपवासं कुर्वन्ति मातु दुर्गायाः आराधनां च कुर्वन्ति। इन दिनों में भक्त उपवास करते हैं और माँ दुर्गा की आराधना करते हैं। उड़िया भाषा में एहि दिन गुडिकरे भक्तमाने उपवास करन्ति ओमां दुर्गांग आराधना करन्ति। पंचमं वाक्यमस्ति नवरात्रेः अन्तिमे दिने जनाः कन्यापूजनं कुर्वन्ति। नवरात्रि के अंतिम दिन लोग कन्या पूजन करते हैं। उड़िया भाषा में नवरात्रिर शेष दिने लोकमाने कन्या पूजन करन्ति। श्रोतारः, कार्यक्रमः अयं सम्प्रति समापन्नो भवति। आशास्ति यत् भवन्तः सर्वे सुखानुभवं कुर्वन्ति। अधुना कार्यक्रमस्य पुष्टिकरणं भवतां समेषां प्रतिपुष्टिप्रक्रियया भवति। तावत् प्रतिपुष्टिः जिज्ञासा मार्गदर्शनं भवताम् अस्मान् सर्वदैव प्रेरयन्ति। स्वकीय प्रतिक्रियां nsdsanskrit@gmail.com इत्यत्र सम्प्रेष्य अस्मान् अनुगृहीताः कुर्वन्तु। तावत्पर्यन्तं कार्यक्रमस्यास्य उद्घोषकस्य प्रणमाञ्जलिं स्वीकुर्वन्तु भवन्तः। नमो नमः।